अन्ते आद्यो आचमनीयकं स्वदां प्राणाय स्वाहा, अपानाय स्वाहा, व्यानाय स्वाहा, उदानाय स्वाहा, समानाय स्वाहा। क्रम क्रम क्रमकार्थे प्रति आचमनीयकं स्वधा। ओम अग्नय स्वाहा, माद्रिय पश्चिमागारः। ॐ भूः स्वाहा, इदमग्नये। ॐ भुवः स्वाहा, इदं वायवे। ॐ सोः स्वाहा, इदं सूर्याय। भूर्भुवस्वः स्वाहा, इदमग्नि वायु सूर्येभ्यः। तन्नो अग्निवर्णस्य विद्वानदेवस्य ज्योतिष्कवह्नितामं शोशोचान विश्वा दिवसा प्रमुग्ध संस्मात् स्वाहात्मग्नि वरुणाभ्यो। सतमग्नि बम्भवति नदिष्ट वरुणररानव्रीहिमुलिकमो सोवानयधि स्वाहा। इदमग्निवरुणाभ्यं अयासग्निसन्निपा सप्तमत्वायासि अयानयज्ञं भैवशतकं स्वाहा। इदमग्नाय जेते शतं वरुणजे सहस्रजज्ञापास विदन्तामहन्त ते वीनमद्य मुञ्चन्तु मरुतं श्लोकाः स्वाहा। इदं वरुणाय विशेभ्य देवेभ्य मरुभ्य श्लोकेभ्यः उदूतमवृणोपासमस्मदनावयमादित्य व्रते स्वाहा। इदं वरुणाय ॐ गणनात्वा गणपति हवामहे, प्रणनात्वं बृहपति हवामहे, रुद्रनात्मनिधिपति हवामहे वसो ममः स्वाहा। इदं गणपतये। ॐ गं गणपतये स्वाहा। इदं।